Namaste devotees. The fifth day coming in first 15 days of Bhadrapada Maas is celebrated as Rishi Panchami. Rishi means saint and Panchami means fifth day. In ancient days, rishis were very powerful and their power was such that they could cure diseases, could see past and future, and also could conduct puja to give children to childless couple. So, on this auspicious day, let's listen to Rishi Dhanvantari mantra. By listening to this Rishi Dhanvantari mantra, devotees will regain their health and enormous wealth will be obtained. It is good to listen to this mantra daily for 10 minutes in the morning. Before that, if you are new to the channel, I request you to subscribe the channel, press the nearby bell icon and select all option and help us to reach the target of 1000 subscribers within this month. Also, like and comment on this video. Now, let's listen to this special and powerful mantra. ॐ वैद्गोत्राचार्य सप्तर्षि धन्वन्तर्ये नमः। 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 ॐ। ॐ वैद्गोत्राचार्य सप्तर्षि धन्वन्तर्ये नमः। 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 ॐ वैद्गोत्राचार्य सप्तर्षि धन्वन्तर्ये नमः।